सर्वेभ्यो नमो नमः। नमो नमः गुरुजी। नमो नमः गुरुजी। नमो नमः गुरुजी। ओम गजाननं भूतगणादिसेवितं कपित्थजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायको। अस्माकं महत् सौभाग्यम् अस्ति। संस्कृत विद्वज्जनानां सम्मेलनम् अत्र बौद्धिक सत्रम् सर्वेषां संस्कृतानुरागिणां सौभाग्यम् अस्ति। नमः सर्वेभ्यः। उत्तर प्रदेश संस्कृत संस्थानेन संचालितायाः ऑनलाइन संस्कृत शिक्षण कक्षाणां बौद्धिक सत्रम् अद्य वर्तते। संस्कृत संभाषण योजनान्तर्गतम् अद्य बौद्धिक सत्रम् समाचर्यते। अत्र परम सौभाग्यम् अस्ति। मुख्य अतिथि महोदयाः श्रीमन्तः डॉक्टर विवेक कुमार मिश्र महोदयाः, अध्यापकाः विवेकानंद राजकीय विद्यालय उन्नाव ये कार्यरताः सन्ति। तेषां स्वागतं, हार्दं स्वागतम्, अभिनन्दनं च करोमि। अस्य कार्यक्रमस्य प्रणेतारः उत्तर प्रदेश संस्कृत संस्थानस्य मान्य निदेशक महोदयाः। अत्र संस्कृत संभाषण समग्र योजनायाः पर्यवेक्षणं कुर्वन्ति याः डॉक्टर चंद्रकला शाक्या महोदया। पुनश्च यस्य नेतृत्वेन एतत् सर्वं प्रशिक्षणं प्रचलति तादृश डॉक्टर सुधीष्ठ कुमार मिश्र महोदयाः। येषां निरन्तरं कक्षा प्रबन्धनं प्रशिक्षणस्य योजनान्तर्गतं सर्वविध व्यवस्था कर्तारः सन्ति। श्रीमन्तः धीरज मैथाड़ी महोदयाः, दिव्यरंजन महोदयाः, सुश्री राधा महोदयाः इति महाभागाः अस्माकं कार्यक्रमस्य वस्तुतः प्रेरणादातारः सन्ति। तेषां कृते अहं हार्दं धन्यवादं समर्पयामि। अस्य कार्यक्रमस्य आयोजन अंतर्गतं मादृशाः प्रशिक्षकाः सन्ति। तेषां स्वागतं, हार्दम् अभिनन्दनं च करोमि। एवं श्रीमान रंजीत तिवारी महोदय, श्रीमान अंशु महोदय, श्रीमान लक्ष्मीकांत पाठक महोदय एते प्रशिक्षकाः। तेषां महद् प्रयासेन एतत् कार्यक्रमः समाचर्यते। अतः तेषां कृते धन्यवादं स्वीकरोमि, धन्यवादं समर्पयामि। अस्य योजनायाः प्राणभूताः संस्कृतानुरागिणः सन्ति, प्रशिक्षकः सन्ति, प्रशिक्षार्थिन्यः सन्ति। ते
पूर्णमनोयोगेन अत्र कार्यक्रमे सहयोगं कुर्वन्ति तान् अपि अहं हार्दं मनसा नमस्करोमि। ते एव वस्तुतः भारतीय संस्कृतेः संरक्षणार्थं तेषां प्रवृत्तिः अत्र दृश्यते। अतः ते सर्वे धन्यवादार्हाः सन्ति। इदानीं कार्यक्रमस्य आरम्भे मंगलाचरणस्य परंपरा अस्ति। अतः मंगलाचरणाय अहं श्री प्रियांचल तिवारी महोदयम् आह्वयामि। ते आगत्य अत्र श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री वेदपुरुषाय नमः। हरि ओम। मा गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वशो मम आहम जानि गर्वधम त्वम जासि गर्वधम। हरि ओम। स्वस्ति न इंद्रो बृहदस्यवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु प्रखदस्वा मरुतः प्रश्निमातरः, सुभञ्जब्बानो विदथे कुजग्मयः, अग्निजवा मनवः, सूर्यचक्षुषो विश्वेनो देवा अवशागवह्निः। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः तुष्टुवाभिषक्तनो ब्रव्यशेमहि देवहितं जदायुः। शतमिन्नु शरदो अन्ति देवा, जत्रा नश्चकरा जरशन्तनो नाम्मा पुत्रासो, जत्र पितरो भवन्ति मानो। मध्यारीरेखतायुर्गन्तोः, आदिरत्यौरादितिरन्तरिक्षमादिधर्माता, शपिता शपुत्रः विश्वे देवा, अदितिः पञ्चजना, आदितर्जातमादितर्जानतमम्माद्यौः। शान्तिरन्तरिक्षगुं शान्तिः पृथिवी, शान्तिरापः शान्तिरोखदयः, शान्तिः वनस्पतयः, शान्तिर्विश्वे देवाः, शान्ति ब्रह्म शान्तिः, सर्वगुं शान्तिः, शान्तिरेव शान्तिः, श्यामा शान्तिरेधि। जतो यतः सवीहसे ततो नो अभयं कुरु, सन्नः कुरु प्रजाभ्यो भयन्नः, पशुभ्यः सुशान्तिर्भवतु। अस्तु, धन्यवादः प्रियांचल तिवारी महोदय। सम्यक् जी भवता कृतम्। इतः परम् अहं सरस्वती वंदनायै आरती त्यागी भगिनी आह्वयामि। तत्र आगत्य नमो नमः। नमो नमः। या कुन्देन्दु तुषारिहारि धवला, या शुभ्रवस्त्रावृता, या वीणामृदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युत शङ्कर प्रभृतिभिः देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्म विचारे सारे परिमाम्, आद्यां जगद्व्यापिनीं, वीणा पुस्तकधारिणीमभयदाम्, जाड्यान्धिकारापिहाम्। हस्ते स्फाटिकमालिकां विदधतीं, पद्मासने संस्थिताम्, वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। अस्तु, धन्यवादः। सरस्वती वंदना अनन्तरम् अहं
संस्थान गीतिकायै भूमिका भगिनीम् आह्वयामि। अत्र आगत्य संस्थान गीतिकां प्रस्तौतु इति। सर्वेभ्यो नमो नमः। मम नाम भूमिका अग्रवाल अस्ति। श्रुति सार भार विचार हारम ग्राह्यत प्रतिपल्मलम निज संस्कृतिं जनमोहिनीं संवर्धयत कविकुलकलम ऋषि मुनि महापुरुषादिभूषित संस्क्रंजनयत श्रुतम् संस्थानम् एतज् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् वसुधादिकविकम्य रचनासारकम् गुणिमन्दिरम् भवभूति पञ्चम वेद भारत भाव भावञ्चन्दिरम् कवि कालिदास कला कलापम् दर्शयत् कवि संस्कृतम् संस्थानम् एतज् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् प्राकत कवित्व विकासकम् मधुपालिका विभावकम् पुरुषार्थ पद संसर्जकम् प्रादेशिकम् गुरुदर्शकम् भाषा प्रसारम् गम्भीरम् लौकिकम् बुद्धभावितम् संस्थानम् एतज् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम् योग प्रयोग पुरोहतिभिः सुराष्ट्र भैरव रक्षकम् नितराणि नित्यचरूषाम् द्रुतम् एव नेत्र विमोचकम् साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकम् संस्थानम् जयतु भुवि उत्तरप्रदेशजम् अद्भुतम्। धन्यवाद। जयतु संस्कृतम् जयतु भारतम्। अस्तु भूमिका भगिनी धन्यवादः। पुनश्च अग्रे अतिथि महोदयाः वर्तन्ते। तेषां स्वागतार्थम् अहम् आरती त्यागी महोदयम् आह्वयामि। स्वागतगीतं प्रस्तौतु इति। धाविन् त्वदीयम् स्वागतम् कुर्मः गुरो गिर्वाणी भाषाया त्वदीयम् स्वागतम् कुर्मः गुरो गिर्वाणी भाषाया त्वदीयम् स्वागतम् कुर्मः दिनमनो धन्यतम एतत् इयम् मङ्गलमयी वेला दिनमनो धन्यतम एतत् इयम् मङ्गलमयी वेला वयम् यत् बालिका एते त्वदीयम् स्वागतम् कदाचित् भावना भक्तिः
न काचित् साधना शक्तिः न काचित् भावना भक्तिः न काचित् साधना शक्तिः परम श्रद्धा सुमाञ्जलिभिः त्वदीयम् स्वागतं कुर्मः महामहनीय मेधाविन् त्वदीयम् स्वागतं कुर्मः किमधिकम् ब्रूमहे श्रीमन् निवेदनमेतदेवैकम् किमधिकम् ब्रूमहे श्रीमन् निवेदनमेतदेवैकम् न बाला विस्मृतिम् नेयाः त्वदीयम् स्वागतं कुर्मः महामहनीय मेधाविन् त्वदीयम् स्वागतं कुर्मः न धूपम् दीपनैवेद्यम् न किञ्चित् भक्तिसाहित्यम् न धूपम् दीपनैवेद्यम् न किञ्चित् भक्तिसाहित्यम् न पुष्पम् चन्दनम् श्रीमन् त्वदीयम् कुर्मः महामहनीय मेधाविन् त्वदीयम् स्वागतं कुर्मः त्वदीयम् स्वागतं कुर्मः। धन्यवादः। उत्तमम् आरती त्यागी भगिनी। धन्यवादः गुरुजी। वाक्पुष्पैः वयम् अतिथिरां स्वागतं कुर्मः। एतस्मिन्नेव क्रमे अग्रे अतिथीनां परिचयार्थं संस्थानस्य वृत्तिकथनार्थं स्वागतार्थं च अहं श्रीमन्तं लक्ष्मीकान्त पाठक महोदयम् आह्वयामि। अत्र आगत्य एतद्विषये वदन्तु। सर्वेभ्यः नमो नमः। नमो नमः। नमो नमः गुरु। नमो नमः गुरु। अन्यांस्तहस्तचरण श्रवणात्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन शिक्षण योजनायाः अंगत्वेन संचालितानां तृतीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन संस्कृत कक्षा समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन् मध्ये समागताः सन्ति। तावदहं समागतानां भागवत शास्त्र मर्मज्ञानां सरसकथा वक्तॄणां विवेकानंद राजकीय महाविद्यालयस्य अध्यापकानां स्वनामधन्यानां श्रीमान् विवेक मिश्र महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकाणां मान्य निदेशकानां विनय श्रीवास्तव महोदयानां हार्दं स्वागतम् अभिनन्दनं च करोमि। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः या पर्यवेक्षणं करोति तादृश योजना सर्वेक्षिकायाः डॉक्टर चंद्रकला शाक्य महोदयायाः हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते
तादृश प्रशिक्षण प्रमुखानां सुदुष्ट कुमार मिश्र महाभागिनामपि स्वागतम् अभिनन्दनं च करोमि। योजना समन्वये कक्षा प्रबन्धने शिक्षक प्रबन्धने च निरन्तरं निरतानां प्रशिक्षण समन्वयकाः धीरज मैठानी, श्रीमान दिव्यरञ्जनः, सुश्री राधा शर्मा इति एतेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्र संचालने सहकृतवत्योः अंशु गुप्ता महोदयानां, पुनश्च सत्यप्रकाश मिश्र महोदयानां, रंजीत तिवारी महोदयानां च स्वागतम् अभिनन्दनं च करोमि। कार्यक्रमे मंगलाचरणं, गीतिकां, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये करिष्यन्ति तेषां शिक्षार्थिनाम् अन्येषाम् उपस्थितानां योजनायाः अस्याः प्राणभूतानां शिक्षार्थिनाम् अन्य सामाजिकानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। सादरं धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवाद महोदयाः, बहुशोभनम्। अनुभव कथनाय इदानीम् अहं मिलिन्द कवलापुरे भगिनीम् आह्वयामि। अत्र आगत्य स्व अनुभव कथनं प्रस्तौतु इति। नमो नमः सर्वेभ्यः। मम नाम मिलिन्द कवलापुरे अस्ति। अहं महाराष्ट्र राज्ये सांगली जनपदे मिरजनगरे वसामि। अहम् एकम् अष्टम हेल्थ केयर मुम्बै स्थित इदम् स्थापने वैद्यकीय विपणन प्रतिनिधिः इति पदे कार्यरत अस्मि। शालान्त जीवने मम प्रथमा भाषा मम मातृभाषा मराठी आसीत् तथा द्वितीया भाषा संस्कृत भाषा आसीत्। संस्कृत भाषा विश्वस्य एका अति प्राचीना भाषा अस्ति। इयं भाषा भारतस्य अनेकाः भाषाणां जननी अस्ति। मम मातृभाषा मराठी भाषायां बहवः शब्दाः सन्ति। इयम् एका संस्कृत प्रचुरा भाषा अस्ति। अस्य मम अभिमानः अस्ति। गुरुवर्य डॉक्टर सत्यप्रकाश मिश्रा महोदयस्य मार्गदर्शने वयं सर्वे जनाः उत्तम अध्ययनं कुर्मः। तस्य अध्ययनम् अति सरलम् अस्ति। इदं कारणेन संस्कृत भाषा अधिका रोचते। उत्तर प्रदेश संस्कृत संस्थानस्य अयं प्रयासः सराहनीयः अस्ति। जयतु संस्कृतं, जयतु भारतम्। नमो नमः। धन्यवादः, बहुशोभनम्। इतः परम् अनुभव कथनाय अरुण कुमार NS महोदयान् आह्वयामि। अत्र आगत्य स्व अनुभव कथनं वदन्तु। सर्वेभ्यो नमो नमः। मम नाम अरुण कुमारः। बेंगलूरुनगरे वसामि। अहं पञ्चभाषा वदामि, परन्तु संस्कृतभाषां न जानामि। संस्कृतभाषा एका सुन्दरभाषा, राष्ट्रभाषा अपि अस्ति। सर्वे भाषस्य माता संस्कृतभाषा इति अहं मन्ये। 20 वर्षपूर्वं पाठशाले अहं संस्कृतभाषां पठितवान्, परन्तु इदानीं न सर्वे विस्मृतवान्। अहं नित्यं संवादं करोमि, परन्तु मन्त्रस्य पूर्णार्थं न जानामि। अतः संस्कृतभाषाम् अध्ययनं कुर्वन् इच्छामि स्म। मम एकः सहकर्मी उत्तरप्रदेश संस्कृत विद्यालये नियोजित संस्कृत ऑनलाइन कक्षस्य परिचयं ददाति। एतद् एकः महत्वपूर्ण कार्यः। अहम् उत्तरप्रदेश सर्वकारस्य मुख्यमन्त्रीम्, अतः विद्यालयस्य सर्वे अध्यापकान् अभिनन्दनं करोमि। अस्माकं गुरुं डॉक्टर सत्यप्रकाश मिश्रा महोदयां च अहं नमामि। एतद् कक्षायाः पर्यन्तं मम संस्कृतभाषस्य ज्ञानम् उत्तमम् अभवत्। अहं द्वितीय संस्कृत शिक्षणं कक्षाम् अपि नामाङ्कनं कृतवन्तः। धन्यवादः। जयतु संस्कृतः, जयतु भारतम्। अस्तु, संस्कृतस्य कृते भवतां प्रयासः सराहनीयः। धन्यवादः। अस्मिन्नेव क्रमे संस्कृत गीत गानाय भगिनी आरती त्यागी महोदय आह्वयामि। संस्कृत गीतं प्रस्तौतु। आरती त्यागी। अस्तु गुरुजी। व्रतपीठ चन्दनमस्मिन् देशे ग्रामो ग्रामसिद्धवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बालाः सर्वे श्रीरामा
मृदपि च चन्दनमस्मिन् देशे ग्रामौ ग्रामसिद्धवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः बालाः सर्वे श्रीरामाः हरिमन्दिरमिदमखिल शरीरम् धन शक्ति जन सेवायै हरिमन्दिरमिदमखिल शरीरम् धन शक्ति जन सेवायै यत्र च क्रीडायै वनराजा धेनुर्माता परम शिवा नित्यं प्रातः शिव गुणगानं दीपनुति खलु शत्रुपरा यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बाला सर्वे श्रीरामा मृदपि च चन्दनमस्मिन् देशे ग्रामौ ग्रामसिद्धवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामः बाला सर्वे श्रीरामः भाग्य विधायिनी जार्जित कर्म यत्र श्रमः श्रियमर्जयति भाग्य विधायिनी जार्जित कर्म यत्र श्रमः श्रियमर्जयति त्याग धनानां तपोनिधीनां गाथां गायति कविवाणी गंगा जलमिव नित्य निर्मलं ज्ञानं शंसति यतिवाणी यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बालाः सर्वे श्रीरामः यत्र हि नैव स्वदेह विमोह युद्धरतानां वीराणां यत्र हि नैव स्वदेह विमोह युद्धरतानां वीराणां यत्र हि कृषकः कार्यरताः सन् पश्यति जीवन साफल्यं जीवन लक्ष्यं न हि धन पदवी यत्र च परशिव पद सेवा जीवन लक्ष्यं न हि धन पदवी यत्र च परशिव पद सेवा यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामः बाला सर्वे श्रीरामः मृदपि च चन्दनमस्मिन् देशे ग्रामौ ग्रामसिद्धवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामः बाला सर्वे श्रीरामः। अस्तु धन्यवादः गुरुजी। धन्यवादः। अस्माकं देशे बालाः सर्वे श्रीरामाः बहु शोभनं भारतवर्षे एव देवाः अवतारं गृह्णन्ति अत्र अस्मिन्नेव क्रमे अनुभवकथनाय रामू मिश्र महोदयम् आह्वयामि अत्र आगत्य स्वकक्षा अनुभवं वदन्तु। नमो नमः सर्वेभ्यो। मम नाम रामू मिश्रः। अहम् उत्तरप्रदेशस्य लखीमपुर खीरी जनपदे निवसामि। अहम् स्नातकोत्तरस्य छात्रः अस्मि। गतमासे अहम् उत्तरप्रदेश संस्कृत संस्थानेन सञ्चालितां संस्कृत सम्भाषण कक्षां कृतवान्। तदा अहम् अनुभूतवान् यत् संस्कृत सम्भाषणं सरलम् अस्ति। पूर्वं मम कृते संस्कृतं वक्तुं कठिनम् आसीत्, किन्तु संस्कृत सम्भाषण कक्षां कृत्वा अधुना मया तत् सुलभं प्राप्तुम् आरब्धम्। अतः पुनः अंशुमहोदयस्य कक्षायाम् अभ्यासार्थम् आगच्छामि। उत्तर प्रदेश संस्कृत संस्थानेन प्रतिमासं यत् निःशुल्कं शिक्षणं पाठ्यते तत् मानव समाजाय अतीव उपयोगी भवति। वयं सम्भाषणं शिक्षित्वा संस्कृत भाषायां निहितं ज्ञानं प्राप्य स्वजीवने परिवर्तनम् आनेतुं शक्नुमः। प्राचीन सभ्यता संस्कृत्या च परिचिताः भवितुम् अर्हमः। यथा वयं सर्वे जानीमः यत् संस्कृत भाषायां किं नास्ति। संस्कृत भाषा वैज्ञानिक भाषा अस्ति। संस्कृत भाषा कल्पवृक्षादिकं फलं ददाति, यस्याः अध्ययनेन वयं सर्वे रोजगारस्य अवसराः संस्काराः च प्राप्तुं शक्नुमः। यदा वयं ज्ञातवन्तः यत् उत्तर प्रदेश संस्कृत संस्थान
प्रतिमासं संस्कृत संभाषण कक्षां चालयति। तदा अहं तस्मिन् भागं गृहीतवान्। तथा च अहम् आगामिनां पीढीनां कृते आग्रहं करोमि यत् ते स्वतन्त्र ज्ञानस्य अस्मिन् गङ्गे निमग्नाः भवेयुः, तस्याः ज्ञानं प्राप्नुयुः, स्वपरिवारे समाजे च भारतीय सभ्यतां संस्कृतिं च प्रवर्धयन्तु। एतैः वचनैः सह अहं स्ववीयां वाणीं विरामामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अस्तु, धन्यवादः रामो मिश्र महोदय। बहुशोभनम्। संस्कृतस्य महत्त्वं वयं सर्वे अवगच्छामः। संस्कृत गीतं प्रस्तोतुम् अभिषेक वाजपेयी महोदयम् आह्वयामि। अत्र आगत्य स्वसंस्कृत गीतम्। नमस्तुभ्यं गुरुजी। सरस सुबोधा विश्वमनोज्ञा ललिता हृदया रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना को कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना व्यास विरचिता गणेश लिखिता महाभारते पुण्य कथा कौरव पांडव संगर मथिता नैव क्लिष्टा न च कठिना कुरुक्षेत्र सम्रांगण गीता विश्ववंदिता भगवत गीता अमृत मधुरा कर्म दीपिका नैव क्लिष्टा न च कठिना सरस सुबोधा विश्व मनोज्ञा ललिता हृदया रमणीया अमृत वाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना। धन्यवाद। अस्तु, धन्यवादः अभिषेक वाजपेयी महोदय। संस्कृतस्य स्वरूपस्य निरूपणं कुर्वन् अत्र येषां वयं प्रतीक्षां कुर्वन्तः स्म तेषां कालः समागतः। इदानीम् अहं मुख्य अतिथि महोदयान् डॉक्टर विवेक कुमार मिश्र महोदयान् आह्वयामि। अत्र अस्मान् स्व आशीर्वचोभिः सिञ्चन्तु इति। सर्वेभ्यो नमो नमः। ध्वनिः आगच्छति वा? आम्। अस्तु। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे कृष्णं वन्दे जगद्गुरुं। नो मीड्यते भ्रवपुषे तदिदं वराय गुञ्जावतंस परिपेच्छल सन्मुखाय वन्यस्रजे कवलवेत्र विशाल वेणुः लक्ष्मश्रिये मृदुपदे पशुपाङ्कजाया अस्ति स्वस्तरुणी कराग्रविगलत् कल्प प्रसूनाप्लुतम् वस्तुत प्रस्तुत वेणुनादलहरी निर्वाण निर्व्याकुलम् स्रस्त्रस्तनिबद्धनी विविलसत् गोपी सहस्रावृतम्
हस्तन्यस्तनतापवर्गमखिलो दारं किशोराकृतिः। नमामि सर्वेभ्यो। अद्य परम सौभाग्यस्य विषयो अयं वर्तते यत् संस्कृत विदुषां मध्ये किंचित कालः मम कृते अपि अस्ति। प्रथमे ये अस्यां योजनायाम् अध्यापकाः प्राध्यापकाः सन्ति, तथा च अनेके विद्वांसाः अस्मिन् समूहपटले विराजमानाः सन्ति। सर्वेषां कृते मम हृदयपक्षतः नमस्कारः अस्ति। संस्थानस्य निदेशकः श्रीमान् वीरेन्द्र श्रीवास्तवः, अनेके चंद्रकला शाक्य तथा प्रशिक्षण प्रमुखाः सुधिष्ठ मिश्र वर्यः, दिनेश मिश्र वर्यः, जगदानंद झा, प्रशिक्षकाः ये सन्ति अंशु गुप्ता, लक्ष्मीकांत पाठकः, सत्यप्रकाशः, डॉक्टर रंजीत तिवारी महोदयः, तेषां कृते ये मम मित्राणि अपि सन्ति। प्रथमे ये मंगलाचरणं कृतवन्तः प्रियांचलः, सरस्वती वंदना या कृतवती, आरती संस्थान गीत का भूमिका प्रस्तुतवती, आरती स्वागत गीतमपि गीतवती, विषय उपस्थापनं लक्ष्मीकांत पाठकः महोदयः कृतवान् अस्ति। अनुभवकथनं यद् भवति स एव मम योजनायाः प्रमुख कार्यम्। यतोहि अध्यापकेन प्राध्यापकेन 20 दिवसेषु अथवा 15 दिवसेषु यत्र कुत्रापि अध्यापितवन्तः तस्य अनुभवं तस्य ज्ञानं कियत् अधीतवन्तः, तो तर्हि छात्राः अनुभवकथने अनुभवकथने वदन्ति इति विषयः प्रमुखः भवति एव। संस्कृत गीतं यथा अभिषेक वाजपेयी महोदयः अपि प्रस्तुतवन्तः। तो विषयः अस्ति बौद्धिकः, सामाजिकः, व्यक्तिगत च विकासः। संस्कृतेन केन माध्यमेन अस्माकं जीवने बौद्धिक विकासः भवितुं शक्यते, सामाजिक विकासः भवितुं शक्यते, अथवा व्यक्तिगत विकासः च अपि भवितुं शक्यते। संपूर्ण भारते अनेकाः भाषाः सन्ति, परन्तु तासु भाषासु संस्कृत भाषायाः उत्कृष्टतः सर्वे जानन्ति, यतोहि सर्वेषां भाषाणां जननी संस्कृतम् एव वर्तते इति तु सर्वे जानन्ति एव, परन्तु तेन माध्यमेन अस्माकं बौद्धिकं विकासः कथं भवितुं शक्यते इति ज्ञानम् अपि परमावश्यकं वर्तते। यतोहि बौद्धिकं केवलं पुस्तकस्य ज्ञानं बौद्धिकं न भवति। यतोहि न केवलं यः पठते स विद्वान् न केवलं भवति यः केवलं पठति। पठनं केवलं पुस्तकेन न भवति, मनुष्य माध्यमेन अपि भवति। यत्र कुत्रापि वयं सर्वे गच्छामः तत्र गत्वा यत्र कुत्रापि वस्तूनि सन्ति, पशवः सन्ति, पक्षिणः सन्ति, खगाः सन्ति, मानवः सन्ति, जन्तवः सन्ति, तेन माध्यमेन अपि बौद्धिकं विकासः भवति। यतोहि जानन्ति सर्वे, काकः यदि वदति तर्हि ज्ञानं किं भवति कि कोऽपि अतिथिः आगमनस्य सूचना भवति। सर्वत्र यत्र कुत्रापि विराजते तेन माध्यमेन बौद्धिकं ज्ञानं वयं कर्तुं शक्नुमः। वृक्षः स्वयं फलं न भक्षति, नदी स्वयं जलं न पिबति, केन माध्यमेन? सर्वत्र यत्र कुत्रापि वयं यदि दृश्यामः तर्हि ज्ञानं भवति कि वृक्षः तु परेषां सर्वेषां कृते फलं ददाति। वृक्षाः ददति फलं के कस्मै कृते?
तर्हि सर्वेषां कृते तर्हि बौद्धिकं तु विकासः भवति अपि सामाजिक विकासः अपि भवति। यतोहि तत्र अनेकेषु ग्रन्थेषु लिखितं वर्तते यत् अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। अयं केवलं मम अस्ति, केवलं भवता अस्ति इति भावना जीवने कुत्रापि कदापि न भवेत्। अस्माकं कृते सर्वत्र ये मानवाः, ये जन्तवः सन्ति, तेषां सर्वेषां दुःख दारिद्र्य यदि अस्ति तर्हि सुख संवेदनायां दुःख संवेदनायां ग्रहीतं परमावश्यकं वर्तते। यतोहि शास्त्रेषु लिखितम् अपि अस्ति, 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परिपीडनम्। पापाय परिपीडनम् यदि मम जीवने मम हस्तेन पापः भवति, पाप के कम किं भवति? परेषां पीडनम्, सर्वेषां पीडनम्, मानवानां पीडनम्, जीवानां पीडनम् यदि मम पक्षतः मम हस्तेन भवति तर्हि मम कृते दुर्भाग्यं वर्तते। सौभाग्यं किमस्ति? सर्वेषां परोपकाराय। परोपकारः केवलं धनेन न भवति, परोपकारः केवलं मनसा न भवति, परोपकारः केवलं जीवेन न भवति, हस्तेन न भवति, मनसा वाचा कर्मणा या कोऽपि सर्वत्र भ्रमणं कृत्वा जीवनस्य सौभाग्यं यदि प्राप्नोति तर्हि केन माध्यमेन? केवलं परेषां परोपकाराय। परोपकारः किं भवति? यदि वयं पश्यामः यत्र कुत्रापि कोऽपि दारिद्र्यशीलः दारिद्र्य अस्ति, तस्य जीवने धनस्य अभावः वर्तते, तस्य जीवने कोऽपि नास्ति, अनाथः अस्ति, तस्य जीवनस्य प्रथम आवश्यकता भवति भोजनस्य। क्षुधा पिपासिताः व्यक्ति जनाः सन्ति, तस्य क्षुधा शान्तकरणेन अपि परोपकारः वयं कर्तुं शक्नुमः। यदि मम द्वारे कोऽपि भिक्षाटनं कृत्वा भोजनस्य याचनां करोति तर्हि किञ्चिदपि विलम्बं न कारयेत्, झटिति तस्य कृते भोजनं दत्वा वयं परोपकारं कर्तुं शक्नुमः। ग्रीष्मकाले जानन्ति सर्वे बहिः जलं न मिलति पक्षिणां कृते, खगानां कृते, जीवानां कृते, तर्हि द्वारे यत्र कुत्रापि जलस्य स्थापनं कुर्यात्। तेन किं भवति? पक्षिणः आगत्य जलं पिबन्ति, पशवः आगत्य मम द्वारे जलं पिबन्ति। यदि ते जलं पिबन्ति तेन हृदय पक्षतः मम कृते आशीर्वादं निर्गच्छन्ति। तेन आशीर्वादेन, तेन आशीर्वचांसि मम जीवने दुर्भाग्यस्य या संभावना भवति तस्य सा संभावना सौभाग्ये परिवर्तिता भवति। तथा एका इतोपि शंका आयाति, जीवने प्रथमं किम आवश्यकम् अस्ति? बौद्धिकं, सामाजिकं अथवा व्यक्तिगत? व्यक्तिगत अन्यतमः पक्षः अस्ति, परन्तु सर्वप्रथमं सामाजिकं जीवनं, मनुष्यः एकः सामाजिकः प्राणी अस्ति। तर्हि समाजे स्थित्वा सामाजिका अवश्यमेव भवितव्यम् इति शास्त्रस्य वचनम्, इति शास्त्रस्य आदिष्टम् अपि अस्ति। तस्य आदर्शस्य पालनं जीवने परमावश्यकं वर्तते। यतोहि ज्ञानिनः सर्वे तु विराजमानाः सन्ति, सर्वेषां मनसि इति भ्रमः अस्ति कि अहं ज्ञानी अस्मि, परन्तु सा ज्ञानी अस्ति न वा इति कः वक्तुं शक्नोति? न जानाति कोऽपि कः ज्ञानी अस्ति, न जानाति कोऽपि कः अज्ञानी अस्ति।
इति संभावनायाः कृते शास्त्रस्य ज्ञानं परमावश्यकम्। व्यक्तिगत यदि भावनायां व्यक्तिगत संस्कृतेन जीवनस्य विकासः यदि वयं पश्यामः तत्र आगच्छति आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः अलसस्य कुतो विद्या। यदि संस्कृते प्रविशामः वयं तत्र ज्ञानं भवति यत् जीवनस्य धनं मूलधनं किमस्ति। जीवनस्य मूलधनम् अस्ति मम स्वास्थ्यं। प्रथमं सुख निरोगी काया तुलसीदास महोदयेन अपि उक्तं शरीरमाद्यं खलु धर्म साधनं। तो साधनं किमस्ति शरीरं। तो शरीरस्य आवश्यकता किं भवति। शरीरस्य आवश्यकता भवति पुष्टिकरणं। पुष्टिकरणं किमर्थम् अस्ति। पुष्टिकरणम् एतदर्थम् अस्ति कि तेन माध्यमेन एव सामाजिकं कार्यं भवितुं शक्यते। तेन माध्यमेन एव व्यक्तिगत कार्यं भवितुं शक्यते। तेन माध्यमेन एव बौद्धिक कार्यकम् अपि भवितुं शक्यते। एतस्मात् कारणात् सर्वप्रथमम् आवश्यकता अस्ति जीवने शरीरमाद्यं। शरीरस्य पुष्टता परमावश्यकम्। शरीरस्य पुष्टता केवलं भोजने न भवितुं शक्यते। यतो हि यथा दुग्धम् अस्ति निम्बुकस्य एक बूंद अपि यदि तत्र प्रविशामः तेन दुग्धस्य उपयोगिता समाप्ता भवति। एतस्मात् विचारात् यदि जीवने एतदर्थं जीवने अपि यदि व्यसनम् आगच्छति व्यसनं धूम्रपानं यदि जीवने मदिरापानं यदि आगच्छति तर्हि जीवने यद् किमपि वयं ग्रहणं कुर्मः शास्त्रस्य अनुकरणं कुर्मः शास्त्रस्य रटनं कुर्मः शास्त्रस्य ज्ञानं कुर्मः कुत्रापि लाभाः वयं न प्राप्तुं शक्नुमः। यतो हि तत्र यदि जीवने दुर्विकाराः आगच्छन्ति तेन एव दुर्विचाराः आगच्छन्ति। दुर्विचारेण समाजे अस्माकं पतनं भवति। तर्हि संस्कृतस्य ज्ञानं यदि वयं कुर्मः तर्हि सर्वेषां मम परमं दायित्वम् एवम् अस्ति कि यत् कुत्रापि यदि वयं भ्रमणं कुर्मः मम जीवने किञ्चित् लेशमात्रमपि दुर्व्यसनस्य स्थानं न भवेत्। संस्कृतस्य अध्ययनस्य इति सर्वप्रथमं संकल्पं भवेत् कि संस्कृतस्य पठनं कृत्वा वयं कुत्रापि व्यसनं न कुर्मः। सर्वत्र मम जीवने यत्र कुत्रापि दुःखं दारिद्र्यस्य दर्शनं वयं कुर्मः तर्हि सर्वेषां ये कुत्रापि दृश्यन्ते तत्र सर्वेषां परोपकारं वयं कुर्मः। संस्कृतस्य संस्कारशीलः या भाषा अस्ति तो मम जीवने संस्कारस्य अपि आवश्यकता अस्ति न वा। तर्हि संस्कारम् अवश्यमेव ग्रहणं कुर्मः। तेन संस्कारेण समाजे वयं संस्कृतस्य प्रसारं कुर्मः। महत् सौभाग्यस्य ये अभ्यर्थिनः सन्ति महत् सौभाग्यस्य विषयोऽयम् अस्ति ये अभ्यर्थिनः ये शिक्षार्थिनः सन्ति एते ये शिक्षकाः ये भवतां समक्षे उपस्थिताः सन्ति यथा अंशुगुप्त महोदयः यथा लक्ष्मीकांत पाठक महोदयः डॉक्टर सत्यप्रकाश महोदयः रंजीत तिवारी ये संस्कृते विशिष्ट उपाधिं प्राप्तवन्तः ते सर्वे भवतां शिक्षकाः सन्ति। तर्हि भवतां सर्वेषां महत् सौभाग्यम् अस्ति। सर्वे नियमित रूपेण समयं विशिष्ट रूपेण समयस्य प्रयोगं कुर्युः। समयः यः किञ्चिदपि मिलति अथवा विशिष्ट रूपेण कार्यं या अस्ति तत्र त्यागं कृत्वा संस्कृतस्य कालांशः यद् आगच्छति तत्र कालांशे आगत्य सर्वे मिलित्वा अवश्यमेव पाठम् अवश्यमेव कालांशं ग्रहणं कुर्युः। यतो हि अयम् अवसरः यदि गतः तर्हि गतः।
एक वारं गतः तर्हि पुनः न आगमिष्यति। वारं वारं निवेदनम् अस्ति, ये अभ्यर्थिनः सन्ति तर्हि संस्कृतस्य अध्ययनं यदि कुर्वन्ति तर्हि मम जीवने मम व्यक्तिगत जीवनस्य अनुभवः अस्ति, यः कोऽपि संस्कृतस्य ज्ञानं करोति तस्य जीवने संस्कृतस्य ज्ञानं परन्तु तत्र विशिष्ट रूपेण भवेत्। तत्र कोऽपि लाभः यदि मम मनसि आगच्छति, तत्र एक दिवसं कालं कुर्मः, एक दिवसे कालांशं ग्रहणं न कुर्मः, यदि अनियमितता भविष्यति तर्हि तु तत्र तु लाभः न भवितुं शक्यते। यतोहि रुग्णः व्यक्ति अस्ति, तत्र चिकित्सकः औषधिं ददाति तो कथयति न वा कि प्रतिदिनं औषधिं ग्रहणं करणीयम्। एतदर्थं प्रतिदिनं यत्र कालांशः भवति तत्र कालांशे आगत्य विशिष्ट रूपेण उपविश्य कालांशस्य ग्रहणम् आवश्यकम् अस्ति। तर्हि वारं वारं धन्यवादं ज्ञापयामि मम कृते। ये सर्वे अध्यापकाः प्राध्यापकाः, ये उत्तर प्रदेश संस्कृत संस्थानस्य शिक्षकाः प्रशिक्षकाः निर्देशकाः आचार्यमण्डलेः प्राध्यापकाः शिक्षण प्रमुखाः ये सन्ति, मम कृते एतस्य समयः प्रदातव्यं येन प्रदत्तः तेषां सर्वेषां कृते वारं वारं धन्यवादं ज्ञापयामि। सर्वे ये अभ्यर्थिनः सन्ति, ये शिक्षार्थिनः सन्ति, तेषां कृते वारं वारं सर्वेभ्यो नमो नमः। नमः संस्कृताय। जीवने नमः संस्कृताय केवलं कथनेन नमः न भवितुं शक्यते, तस्य आवश्यकता अस्ति सर्वेषां कि तस्य कृते अभ्यासम् अपि आवश्यकम्। अनभ्यासे विषम विद्या। वारं वारं ग्रहणं कुर्वन्तु। वारं वारं यदि कुत्रापि यदि किञ्चिदपि अवसरः प्राप्नुवन्ति तर्हि अवश्यमेव तस्य लाभं तस्य उपयोगं प्राप्नुमः इति उक्त्वा अहं विरमामि। एकवारं पुनः सर्वेभ्यो नमो नमः। धन्यवादाः डॉक्टर विवेक कुमार मिश्र महोदयाः। यथा नाम तथा गुण विवेकानंदवत् विवेकानंद विद्यालये ये महोदयाः वर्तन्ते। अस्माकं महत् सौभाग्यम् अस्ति अत्र सम्मेलने। अस्तु, एतस्मिन्नेव क्रमे धन्यवाद ज्ञापनाय श्रीमान् अंशु महोदयान् अहम् आह्वयामि। अत्र आगत्य ये उपस्थितजनाः सन्ति तान् धन्यवाद महोदय। मम ध्वनि श्रूयते वा? आमां श्रूयते। मम ध्वनि श्रूयते वा? आम् ध्वनिः। आम् आचार्य। अस्तु, सर्वेभ्यः निवेदनमस्ति यत् सर्वे स्वकीय माइक पिधानं सर्वदा कुर्वन्तु। यथा कक्षायां भवन्तः तूष्णीम् उपविशन्ति। तो क्षम्योऽस्मि अहं पूर्वं तु यत् अहं यात्रायाम् आसम्, पुनः यानं स्थित्वा अहं भवताम् आज्ञायाः पालनं कुर्वन् अस्मि। यथा निर्देशितं सत्प्रकाश महोदयेन यत् अत्र आगतानां अभ्यर्थीनां तत्र कक्षायां पठन्तानां तत्र अतिथीनां सर्वेषां कृते धन्यवाद ज्ञापनं मया करणीयम्। तन्निमित्तं महोदयस्य सर्वप्रथमम् अहं धन्यवादं ज्ञापयामि यद् महोदयः मम कृते अवसरं कल्पितवन्तः। सर्वेभ्यो नमो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन अत्र बौद्धिक सत्रं समाचर्यते। तस्य अंतर्गतम् आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनम्। अद्य अस्माकं सौभाग्यं यत् अस्माकं मध्ये संस्कृतस्य परम विदुषः डॉक्टर विवेक मिश्र महोदयः अस्मन् मध्ये समागताः सन्ति। तावदहं वक्तृरूपेण समागतेभ्यः संस्कृत विदुषेभ्यः ये विवेकानंद राजकीय विद्यालये
तत्र अध्यापकाः सन्ति उन्नाव नगरे, अहं महोदयस्य हार्दं धन्यवादं ज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः, अस्मत् संरक्षकेभ्यः, मान्य निदेशकेभ्यः, श्रीमन्तेभ्यः, विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं ज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षणं करोति तस्यै योजना सर्वेक्षिकायै डॉक्टर चंद्रकला शाक्या महोदयायै हार्दं धन्यवादं विज्ञापयामि। समग्रे प्रशिक्षणं येषां नेतृत्वं सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुदिष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। पुनश्च योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षक प्रबंधने च निरंतरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैठाणी वर्येभ्यः, श्री दिवरंजन वर्येभ्यः, सुश्री राधा शर्मा वर्यायै एतेभ्यः सर्वेभ्यः हार्दं धन्यवादं विज्ञापयामि। तत्र संचालने सकृद्वद्भ्यां लक्ष्मीकांत पाठक महोदयः, डॉक्टर सत्यप्रकाश मिश्र महोदयः, पुरुष रंजीत तिवारी महोदयः, एतेषां प्रति अपि हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, गीतिकां, प्रतिभा प्रदर्शनम्, अनुभव कथनम् एतेषु ये छात्राः भागं ग्रहणं कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अपि हार्दं धन्यवादं विज्ञापयामि। पुनश्च अत्र अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पौनापुन्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादः। नमो नमः, शुभरात्रि, नमस्ते। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। ये सर्वेषां कृते धन्यवादं व्याहरन्ति तेषां कृते अहं धन्यवादं विज्ञापयामि। तस्मिन्नेव क्रमे शान्ति सत्यप्रकाश महोदय अभवत्, धन्यवादः। शान्ति मंत्रे मंत्राय नंदिनी दीक्षित भगिनीम् आह्वयामि। भवतां माइक पिधानमस्ति महोदय। नंदिनी दीक्षित महोदयम् आह्वयामि शान्ति मंत्रार्थम्। अत्रागत्य प्रस्तुत। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने गंजन वदने जयति चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहत दिशि दिशि पावन संस्कृत धारा, पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। अस्तु, धन्यवादः। एषः कार्यक्रमः इदानीं समाप्तिं प्रति गच्छति। सर्वेभ्यो नमो नमः, धन्यवादाः। पुनर्मिलामः। शुभरात्रिः। गुरुजी धन्यवाद। नमो नमः। नमो नमः गुरु।